ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ನಾನು ಈಗಾಗಲೇ ಸೌಂದರ್ಯ ಲಹರಿಯನ್ನು ಒಂದು ಸಾರಿ ಹತ್ತು ಭಾಗಗಳನ್ನಾಗಿ ಮಾಡಿ ಹತ್ತು ಹತ್ತು ಶ್ಲೋಕಗಳು ಒಂದು ಭಾಗ ಆ ಹತ್ತು ಶ್ಲೋಕಗಳು ಒಂದೊಂದು ಬೇರೆ ಬೇರೆ ರಾಗದಲ್ಲಿ ಇರುತ್ತೆ ಹತ್ತು ರಾಗಗಳಲ್ಲಿ ಇರುತ್ತೆ ಅದನ್ನು ಅಪ್ಲೋಡ್ ಮಾಡಿದ್ದೇನೆ ಆಗಲೇ ಆದರೆ ಈಗ ಅಪ್ಲೋಡ್ ಮಾಡ್ತಾ ಇರೋದು ಹತ್ತು ಹತ್ತು ಶ್ಲೋಕಗಳು ಎಲ್ಲ ಒಂದೇ ರಾಗದಲ್ಲಿರುತ್ತೆ ನೂರು ಶ್ಲೋಕಗಳು ಕೂಡ ಇದು ಮೂರನೇ ವಿಡಿಯೋ ಅಂದರೆ ಇಪ್ಪತ್ತೊಂದನೇ ಶ್ಲೋಕದಿಂದ ಮೂವತ್ತನೇ ಶ್ಲೋಕದವರೆಗೂ ನೀವು ಆರಾಮವಾಗಿ ಇದರ ಜೊತೆ ಹಾಡಿ ಹಾಡಿ ಕೇಳಿ ಕೇಳಿ ಕಲಿಯಬಹುದು ಸುಲಭವಾಗಿದೆ ತಟಿ ಲೇಖಾ ತಪನಶಶಿ ತಪನ ಶಶಿವೈಶ್ವಾನರಮಯೀಷ್ಣಾಂ ಷಣ್ಣಾಂ कमलानां तव कलां महापद्माटव्यां हृदि मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरीम् भवानी त्वं दासे मयि वितरदृष्टिं सकरुणा मितिस्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द स्फुटमकुटनीराजितपदा त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपमपि शङ्के हृतमभूत् यदेतत्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्या तिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वम् तदिदमनुगृह्णाति च शिवः स्तवाज्ञामालम्ब्य क्षणचलितयोर्भूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे पूजा पूजा

व्रजति हरिराप्नोति विरतिं विनाशं वी कीनाशो भजति धनदोयाति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मिलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्या क्रमणमशनाद्याहुतिविधिः प्रणामसंवेशः सुखमखिलमात्मार्पणदृशा सपर्या तव भवतु यन्मे विलसितम् सुधामप्यस्वाद्य प्रतिभय जरा मृत्युहरिणीं विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालं यत्क्षीलम् कबलितवतः कालकलना न शम्भोस्तन्मूलम् तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरः कैटबभिदः कठोरे कोटीरे स्खलसि जहिभारिमकुटम् मकुटम् तेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थानि तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर् घृणिभिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्नेर्विरचयति नीराजनविधिम् ಧನ್ಯವಾದಗಳು